यस्मिन्नाम चतुर्भुजाः यस्मिन्नाम चतुर्भुजाः हरिमणि हरिमणि श्यामावदातत्विशो श्यामावदातत्विशो नानाभूषण नानाभूषण रत्नदीपित दिशो रत्नदीपित दिशो राजद्विमानालयाः राजद्विमानालयाः भक्तिप्राप्त भक्तिप्राप्त तथा विधोन्नतपदाः तथा विधोन्नतपदाः दिव्यन्ति दिव्याजनाः दिव्यन्ति दिव्याजनाः तत्ते धाम तत्ते धाम निरस्त सर्वशमलम् निरस्त सर्वशमलम् वैकुंठ रूपं जयेत् वैकुंठ रूपं जयेत् Now again let us repeat the sloka. यस्मिन्नाम चतुर्भुजाः यस्मिन्नाम चतुर्भुजाः हरिमणि हरिमणि श्यामावदातत्विशो श्यामावदातत्विशो नानाभूषण नानाभूषण रत्नदीपित दिशो रत्नदीपित दिशो राजद्विमानालयाः राजद्विमानालयाः भक्तिप्राप्त भक्तिप्राप्त तथा विधोन्नतपदाः तथा विधोन्नतपदाः दिव्यन्ति दिव्याजनाः दिव्यन्ति दिव्याजनाः तत्ते धाम तत्ते धाम निरस्त सर्वशमलम् निरस्त सर्वशमलम् वैकुंठ रूपं जयेत् वैकुंठ रूपं जयेत् Now let us chant line by line slowly. यस्मिन्नाम चतुर्भुजाः हरिमणि श्यामावदातत्विशो यस्मिन्नाम चतुर्भुजाः हरिमणि श्यामावदातत्विशो नानाभूषण रत्नदीपित दिशो राजद्विमानालयाः नानाभूषण रत्नदीपित दिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदाः
दीव्यन्ति दिव्या जनाः भक्ति प्राप्ते तथा विधोन्नत पदाः दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्व शमलम् वैकुंठ रूपं जयेत् तत्ते धाम निरस्त सर्व शमलम् वैकुंठ रूपं जयेत्। Now again let us repeat the sloka line by line slowly. यस्मिन्नाम चतुर्भुजाः हरिमणि श्यामावदातत्विशो यस्मिन्नाम चतुर्भुजाः हरिमणि श्यामावदातत्विशो नानाभूषण रत्नदीपित दिशो राजद्विमानालयाः नानाभूषण रत्नदीपित दिशो राजद्विमानालयाः भक्ति प्राप्ते तथा विधोन्नत पदाः दीव्यन्ति दिव्या जनाः भक्ति प्राप्ते तथा विधोन्नत पदाः दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्व शमलम् वैकुंठ रूपं जयेत् तत्ते धाम निरस्त सर्व शमलम् वैकुंठ रूपं जयेत्। Now let us chant the whole sloka slowly. Yasminnama chaturbhujaha harimani shyamavada tatvisho nana bhushana ratna deepita disho राजद्विमानालयाः भक्ति प्राप्ते तथा विधोन्नत पदाः दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्व शमलम् वैकुंठ रूपं जयेत्। Now again let us repeat the whole sloka slowly. यस्मिन्नाम चतुर्भुजाः हरिमणि श्यामावदातत्विशो नानाभूषण रत्नदीपित दिशो राजद्विमानालयाः भक्ति प्राप्ते तथा विधोन्नत पदाः दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्व शमलम् वैकुंठ रूपं जयेत्।
Now let us practice how we should chant in the Parayanams. This version will be little bit faster, okay? यस्मिन् नाम चतुर्भुजा हरिमणि श्यामावदातत्विशो नानाभूषण रत्न दीपित दिशो राजत्विमानालयाः भक्ति प्राप्त तथा विधोन्नत पदाः दीव्यन्ति दिव्या जनाः तत्थे धाम निरस्त सर्वशमलं वैकुंठ रूपं जये। सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा गुरुवायूरप्पा चरणम्।